उद्वेति सुभग इत्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठषिः सूर्यो देवता त्रिष्टुप्छन्दः जपे विनियोगः ओ उद्वेति सुभगो विश्वचक्षुः साधारणः सूर्यो मानुषाणाम् चक्षो मित्रस्य वरुणस्य देवश्चर्मे वयः समविव्यक्तमा आंसि प्रसवेता जनानाम् सूर्यस्य चक्रम् पर्या सन्नयदे एतशो महातिधूर्षु युक्तः विभ्राजामान उषसा आमुपस्था आद्रेवैरुदे एष मे एदेवः साविता चच्छन्दयः सा आनम् न प्रामिनाति धामा देवो रुक्म ओरुचक्षा उदे एति दूरे अर्थस्तरनिर्भ्रामानः नो नञ्जनाः सूर्ये एण अयन्नर्था आ आंसे उदुत्यरित्यस्य सूक्थस्य मयितावरुणिर्वसिष्ठषिः सूर्यो देवता प्रकाशच्छन्दः अनन्त्यापुरवुष्णिक जपे विनियोगः ओ उदुत्यदर्शतम् एति प्रतिह्वरे यदे एमाशुर्वहाति देव एताशो विश्वस्मै चक्षासे अरम् शीर्ष्णशेषर्ष्णो जगातस्तस्थुषस्पतिम् समया विश्वमारजाः सप्त स्वसाय सूर्यम् वह हरितो रथे तच्चक्षुर्देवहेतम् शुक्रमुच्चरात् पश्ये एम शरदः शतम् जीवे एम शरदशतम् ओ नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवा आन्त्रमालाधरम् शङ्खम् चक्राब्जायुधारिणम् श्रीनरसिंहम् महावीरम् नमामि आश्चर्यमेतदभिवीक्षितु काम राज्ञा सहैव निरग प्रथित प्रभावः

समस्ततेजोमय दिव्यरूपम् पुना तु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् गूढमतिप्रबोधम् धर्मस्य वृद्धिम् कुरुते जनानाम् यत् सर्वपापक्षयकारणम् च का। पुना तु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् व्याधि यदृग्यजुःसामसु सम्प्रगीतम् प्रकाशित येन च भूर्भुवः स्वः पुना माम् दत्स यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुना माम् यन्मण्डलम् सर्वजनैश्च पूरितम् ज्योतिश्च कुर्यादिहमर्त्यलोके